आमाम् अवश्यम्। श्रीगुरुभ्यो नमः। प्रतिवर्षं वेदविज्ञानशोधसंस्थानपक्षतः सारस्वतग्रन्थाध्ययनमाला इति नाम्ना बह्व्यः कार्यशालाः आयोज्यन्ते। अस्मिन् वर्षे विशेषेण सिद्धान्तबिन्दुकार्यशाला इयम् आयोजिता वर्तते। कार्यशालायाः आरम्भानन्तरं सप्ताहद्वयम् अतीतं। तत्र प्रथमसप्ताहे विशेषे अत्यन्तं सरलतया अस्मान् उद्बोधयामासुः। इदानीं तृतीयसप्ताहेऽस्मिन् अस्मान् उद्बोधयितुं समुपस्थिताः सन्ति विद्वांसः डॉक्टर रघुमहाभागाः। इमे पूर्वं प्रबोधिनी गुरुकुले पञ्चवर्षाणि विज्ञानगुरुकुले सप्तानां वर्षाणां वेदविज्ञानगुरुकुले एव अनेकान् छात्रान् अध्यापकत्वेन कार्यं कुर्वाणाः। इतः परं प्रश्नानां च अन्ते अवसरः भवति। वयं सर्वेपि प्रश्नमपि निस्सङ्कोचं शक्नुमः। प्रायः शब्दः मध्ये गतः इति भाति। मम शब्दः तु सम्यक् श्रूयते खलु? हाँ। अत्र अहं यत्र अस्मि तत्र महती वृष्टिः अस्ति। कदाचित् विद्युत् गच्छति चेत् अहं वीडियो आफ् कृत्वा केवलम् आडियो माध्यमेन एव पाठयामि इति आदौ एकं निवेदनम्। दातारं सर्वसम्पदां लोकाभिरामं श्रीरामं भूयो भूयो नमाम्यहं। श्रीगुरुभ्यो नमः। श्रीशंकराचार्य नवावतारं विश्वेश्वरं विश्वगुरुं प्रणम्य वेदान्तशास्त्रश्रवणालसानां बोधाय कुर्वे कमपि प्रबन्धम्। एतावत्पर्यन्तम् उभाभ्याम् आचार्याभ्यां पाठनं कृतमस्ति। आदौ ग्रन्थस्य आरम्भः किमर्थम् अपेक्षितः अस्ति इति उपपादनं जातं। ततः अनन्तरं प्रथमः श्लोकः उक्तः, प्रथमश्लोकस्य अर्थवर्णनं च जातं। ततः अनन्तरम् अर्थवर्णनवेलायाम् एव अध्यासस्य विचारः आरब्धः आसीत्। अध्यासस्य विषये ईषद् उक्त्वा ततः अनन्तरम् अग्रिमं विषयं नयामि। अन्तिमपाठे अन्ते अध्यासस्य विषये आक्षेपाः कृताः आसन्। तेषाम् ईषदिव समाधानं च कृतम् आसीत्। अध्यासः नाम परत्र परावभासः, अन्यत्र अन्यस्य अवभासः इति अर्थः। शुक्तिकायां रजतस्य अवभासः अयमेव अध्यासः इति पदेन कथ्यते। एवमेव आत्म अनात्मनोः परस्परम् अध्यासः भवति इति वेदान्तिभिः वक्तुम् इष्यते। आत्मनि अनात्मनः अध्यासः, एवमेव अनात्मधर्माणाम् अध्यासः, एवं विपरीतक्रमेण च अध्यासः वक्तुम् इष्यते। सः अध्यासः भवितुं नार्हति इति पूर्वपक्षिणः आक्षेपं कृतवन्तः आसन्। पूर्वपक्षिणां कः अभिप्रायः इत्युक्ते अध्यासः भवितुं नार्हति। तत्र विकल्पः क्रियते। किम् आत्मनि अनात्मनः अध्यासः वेदान्तिभिः वक्तुम् इष्यते अथवा अध्यासः वक्तुम् इष्यते इति। प्रथमं तावत् आत्मनि अनात्मनः अनात्मधर्माणां च अध्यासः भवितुं नार्हति। किमर्थम् इत्युक्ते अध्यासः यत्र जायते तत्र के अंशाः सन्ति इति प्रथमम् अवलोकयामः। शुक्तिकायां रजतस्य अध्यासो भवति। तत्र किं जातमस्ति इत्युक्ते
प्रथमं शुक्तिकायाः सर्वथा भानं नास्ति, सर्वांशेन भानं नास्ति। द्वितीयं शुक्तिकायां कश्चन सामान्यांशः वर्तते, कश्चन विशेषांशः वर्तते। तृतीयम् अस्ति शुक्तिकायाः रजतस्य च सादृश्यं वर्तते इति। तथा च सामान्यांशः विशेषांशः इति अंशद्वयं भवेत्। सर्वथा सर्वदा भासमानत्वं न भवेत्, किंचित् भासते किंचित् न भासते इति भवेत्। अनन्तरं सादृश्यं च भवेत्। तदानीम् एव अन्यत्र अन्यस्य आरोपः भवितुम् अर्हति। परन्तु आत्मनि इदं त्रयं नास्ति। निस्सामान्य विशेषत्वात् आत्मनः आत्मनि अध्यासः भवितुं नार्हति। आत्मा सर्वथा सर्वदा प्रकाशमानः अस्ति इति कृत्वा आत्मनि अध्यासः भवितुं नार्हति। अनन्तरम् आत्म अनात्म प्रकाशवत् विरोधो वर्तते। अतः अपि आत्मनि अनात्मनः अध्यासः भवितुं नार्हति। तथा च प्रथमः विकल्पः निरस्तः भवति। इतः परं द्वितीयः विकल्पः आसीत् अनात्मनि आत्मनः अध्यासः इति। इदम् अपि भवितुं नार्हति। किमर्थम् इत्युक्ते यदि अनात्मनि आत्मनः अध्यासः उच्येत तर्हि शुक्तिकायां रजतम् आरोपितं खलु, तद् रजतम् असत्यं। यथा तद्वत् अनात्मनि आरोपितस्य आत्मनः असत्यत्वं स्यात्। अनात्मनः अपि असत्यत्वम् उच्यते, आत्मनः अपि असत्यत्वम् उच्यते, तथा च शून्यवादः आयाति। इदं च वेदान्तिभिः नैव इष्यते। इदं प्रथमम्। यदि तावत् अनात्मनः सत्यत्वम् अभ्युपगम्यते, अनात्मनि आत्मनः आरोपः भवति, अनात्मा च सत्यः इति यदि उच्येत तर्हि अनात्मनः कदापि निवृत्तिर्न भवति, निवृत्तिर्नास्ति इति कृत्वा कदापि मोक्षः एव नैव स्यात् इति अन्यः क्लेशः। श्रुतिः तावत् अनात्मना निवृत्तिं कथयति ज्ञानेन। यदा ज्ञानम् उत्पद्यते तदानीम् अनात्मनां निवृत्तिर्भवति इति श्रुतिः कथयति। अथवा अनात्मनां साक्षात् मिथ्यात्वं कथयति, नेह नानास्ति किंचन इत्यादि श्रुत्या। अतः अनात्मनि आत्मनः आरोपः भवितुं नार्हति। अयमपि विकल्पः निरस्तः। अतः अध्यासः सर्वथा भवितुं नार्हति इति प्रथमं स्थापितं। ततः अनन्तरम् आक्षेपः कृतः अध्यासः वक्तव्यश्चेत् अध्यासकारणम् अविद्या अपि वक्तव्या। अविद्या या वर्तते सा कथं कल्प्यते भवद्भिः? आत्मनि अध्यस्ततया अविद्या कल्प्यते वा अनध्यस्ततया अविद्या कल्प्यते वा इति पुनः विकल्पः क्रियते। यदि अनध्यस्ता सा अविद्या तर्हि अविद्यायाः निवृत्तिः नास्ति, अविद्यायाः निवृत्तिर्नास्ति इति कृत्वा अविद्यानिवृत्त्या मोक्षः इति यः सिद्धान्तः सः सिद्धान्तः भज्येत इति प्रथमः क्लेशः। यदि तावत् अविद्यायाः अपि मिथ्यात्वम् अभ्युपगम्यते, अध्यस्तत्वम् अभ्युपगम्यते तर्हि स्वयं अविद्या स्व अध्यासार्थं स्वम् एव अपेक्षते अथवा स्वामेव अपेक्षते इति आत्माश्रयः दोषः। अतः अपि अध्यासः भवितुं नार्हति। एवं रूपेण अनेके आक्षेपाः कृताः। भ्रमप्रमादि व्यवस्था उपपादयितुं न शक्यते इत्यपि आक्षेपः कृतः। एकः एव आत्मा चेत् सौगतमतप्रवेशः इत्यपि आक्षेपः कृतः आसीत्। इतः परं तत् समाधानं वक्तव्यमस्ति। ईषत् समाधानं तत्रैव आरब्धम् आसीत्। तत् समाधानस्य संक्षेप तत् समाधानं संक्षेपतः इदानीं निरूप्यते। अहं मनुष्यः, अहं कर्ता इत्यादि अनुभवः अस्माकं सर्वेषां वर्तते। सम्यक्? अथवा इत्यादि ज्ञानम् अस्माकं सर्वेषां वर्तते।
इदं कीदृशं ज्ञानम् इति पर्यालोचनीयं वर्तते। इदं किं भ्रमात्मकं ज्ञानम् अथवा प्रमात्मकं ज्ञानम् अथवा स्मृतिरूपं ज्ञानम् इति पर्यालोचनं कुर्मः। प्रथमं तावत् इदम् अहं कर्ता इत्यादि ज्ञानं स्मृतिरूपं भवितुं नार्हति। किमर्थम्? अपरोक्षत्वात्। कर्तृत्वादिकं तावत् अपरोक्षतया अनुभूयते, अतः किम् इत्युक्ते स्मृतिरूपं भवितुं नार्हति। अस्तु, प्रमा वा इत्युक्ते प्रमा अपि भवितुं नार्हति। श्रुतिः तावत् भ्रमत्वं कथयति, अथवा अहं कर्ता अहं भोक्ता इत्यादि अनुभवः यः वर्तते तेन अनुभवेन आत्मनि कर्तृत्वादिकं प्रतीयते, तत् कर्तृत्वादिकं नास्ति इति श्रुतिः कथयति। तथा च आत्मनि प्रतीयमानं कर्तृत्वादिकं वास्तवं भवितुं नार्हति। अतः अहं कर्ता इत्यादि ज्ञानं प्रमाण इति एतावत् पर्यन्तं पूर्वं पाठितम् अस्ति। इतः परम् एव मया पाठनीयम् अस्ति। इतः परं पंक्तिः एवम् अस्ति, तस्मात् परिशेषात् भ्रान्तिरियम् इति स्थिते तत्कारणम् अपि योग्यं किञ्चित् कल्पनीयम् इति पंक्तिः तथा पाठ्यते। अहं कर्ता इत्यादि ज्ञानं प्रमा अपि न स्मृतिः अपि न इति स्थिते भ्रमः इति स्वीकर्तव्यम् अथवा भ्रान्तिः इति स्वीकर्तव्यम्। तत्स्वीकरणे सति किं जायते इति ग्रन्थकाराः कथयन्ति। पश्यन्तु, तस्मात् परिशेषात् भ्रान्तिः इयम् इति स्थिते आत्मनि प्रतीयमानं यत् कर्तृत्वादिकं वर्तते तद् भ्रान्तिरूपम् इति स्थिते तत् कारणम् अपि योग्यं किञ्चित् कल्पनीयम्। भ्रान्तेः कारणं किञ्चित् योग्यं कल्पनीयम्। योग्यं कल्पनीयम् इति विशिष्य कथ्यमानम् अस्ति। यत् परिणामं प्राप्तुम् अर्हति तादृशं कारणं कल्पनीयम् इति अभिप्रायः अस्ति। इतः परं कल्पना कथं क्रियते, कस्य कल्पना क्रियते इत्यादिकं क्रमशः निरूप्यते। पंक्तिः लघ्वी अस्ति, अग्रिमा पंक्तिः, परन्तु अर्थः गहनः वर्तते। पंक्तिम् आदौ पठामि, ततः अनन्तरम् एकैकम् अंशं पूरयन् गच्छामि। पश्यन्तु, कल्प्यमानं च तत् अद्वितीये आत्मनि अध्यस्ततया एव धर्मिग्राहकमानेन सिद्ध्यति इति न जानामि इति साक्षि प्रतीति सिद्धम् अनिर्वाच्यम् अज्ञानमेव तत्। कल्प्यमानं यद्वर्तते तत् अज्ञानम् एव इति अन्वयः अस्ति। सम्यक्? अत्र कश्चित् सन्देशः आगतः इति। स्क्रीन शेयर कर्तुं पृच्छन्ति, तत्र आयोजकाः किञ्चित् पश्यन्तु। हाँ, कल्प्यते इति शब्दस्य अर्थम् आदौ अवगच्छामः। कल्प्यते इत्यस्य अर्थः वर्तते अर्थापत्ति प्रमाणेन वा अथवा अनुमानेन प्रमाणेन साध्यते इति। तथा च प्रकृते अज्ञानं यत् भ्रमस्य कारणं वर्तते तत् अर्थापत्ति प्रमाणेन वा अथवा अर्थापत्ति प्रमाणेन अथवा अनुमानेन कल्पनीयम् इति अर्थः। इतः परम् अज्ञानं कुत्र कल्पनीयम् इति चिन्तयामः। अज्ञानं तावत् यत्र कार्यम् अस्ति तत्रैव कल्प्यते। अहं कर्ता इत्यादि अनुभवः आत्मनि जायमानः अस्ति, अतः तस्य कारणं कुत्र कल्प्यते इत्युक्ते तत्रैव कल्प्यते यत्र अनुभवः जायते। आत्मनि अनुभवः जायमानः अस्ति,
अतः आत्मनि एव अज्ञानं कल्प्यते इति स्थितं। सम्यक्। अतः प्रथमः अंशः सिद्ध्यति। पश्यन्तु, तत अद्वितीये आत्मनि कल्प्यते इति। इतः परं प्रश्नः एकः आगच्छति, कथम् अद्वितीये आत्मनि कल्प्यते इति। तत्र प्रमाणं किम् इति। तत्र एकं तु अनुमानं प्रमाणं प्रदर्शयामि, अथवा अर्थापत्तिप्रमाणेन वा निरूपणं कर्तुं शक्यते इति कृत्वा अर्थापत्तिप्रमाणम् अपि प्रदर्शयामि। तत्र अनुमानप्रयोगः एवं भवितुम् अर्हति। अहं मनुष्यः इत्यादि भ्रमः सोपादानकः कार्यत्वात् घटवत् इति। अहं मनुष्यः इत्यादि भ्रमः सोपादानकः कार्यत्वात् घटवत्। घटः वर्तते, घटे कार्यत्वम् अस्ति, एवमेव सोपादानकत्वम् अस्ति। तथा च यथा घटे कार्यत्वम् अस्ति इति कृत्वा सोपादानकत्वं वर्तते, अनेन एव प्रकारेण अहं मनुष्यः अथवा अहं कर्ता इत्यादि भ्रमे अपि कार्यत्वम् अस्ति इति कृत्वा सोपादानकत्वम् अस्ति। तथा च किञ्चित् उपादानम् अस्ति इति सिद्ध्यति। इदानीम् उपादानं कारणं कथं सिद्ध्यति अनेन अनुमानेन इति चेत् तत्र कश्चन नियमः वर्तते। यत् विधेयतावच्छेदकं वर्तते तदपि असति बाधके विधेयं भवति इति। तथा च प्रकृते अनेन एव अनुमानेन उपादानं कारणम् अपि सिद्ध्यति। तद्यद् उपादानं कारणं तदेव अज्ञानम् इति पश्चात् निरूप्यते। अथवा अर्थापत्ति प्रमाणम् अपि अत्र वक्तुं शक्यते। अर्थापत्ति प्रमाणं कथं भवति इत्युक्ते, कश्चित् देवदत्तः वर्तते, सः दिवाकाले न भुङ्क्ते, तस्य पीनत्वं च वर्तते। दिवाकाले अभुञ्जानस्य देवदत्तस्य पीनत्वम् अनुपपन्नं, तद् उपपादनार्थं रात्रिभोजनं कल्प्यते। एवमेव अहं कर्ता इत्यादि ज्ञानस्य भ्रान्तित्वम् अनुपपन्नं, तद् उपपादनार्थम् अज्ञानं कल्प्यते। तथा च अर्थापत्ति प्रमाणेन अनुमान प्रमाणेन वा अज्ञानं कल्प्यते इति सिद्धम्। अज्ञानं कल्प्यते इति मया सिद्धवत् कृत्वा उच्यमानमस्ति। वस्तुतः किञ्चित् कारणम् एव कल्प्यते, तद्यत् कारणं तद् अज्ञानम् इति पश्चात् वक्तव्यमस्ति। मया सिद्धवत् कृत्वा एव उच्यमानमस्ति। इतः परम् एकः अन्यः आक्षेपः आगच्छति। इदानीं यदि अज्ञानं कल्पितं तद् अज्ञानं सत्यमेव स्यात्। यदि सत्यम् इति उच्येत तर्हि पुनः पूर्वोक्तः क्लेशः आयाति। कः पूर्वोक्तः क्लेशः इत्युक्ते, अज्ञानं सत्यम्, अज्ञानं सत्यम् इति कृत्वा तस्य निवृत्तिः न भवति, तथा च मोक्षः न स्यात् इति पूर्वम् उक्तः क्लेशः पुनः आयाति। अतः अज्ञानं कथं कल्प्यते इत्येतदपि निरूपणीयं भवति। तदुच्यते अज्ञानम् आत्मनि अध्यस्ततया एव धर्मिग्राहक प्रमाणेन कल्प्यते इति। अत्र धर्मिग्राहक प्रमाणेन कल्प्यते इति कथनं कृतमस्ति। इदम् अस्य अर्थः कः इति उच्यते। धर्मि शब्देन अर्थापत्ति प्रमाणेन अनुमान प्रमाणेन वा यत् साधयितुम् इष्यते तद् ग्रहणीयं वर्तते। तेन धर्मिग्राहक प्रमाणेन एव धर्मिणः धर्मः अपि सिद्ध्यति इति विवक्षा वर्तते। उदाहरणं कथयामि तदानीम् अवगम्यते। अनुमानेन ईश्वर सिद्धिं कुर्वन्ति तार्किकाः। तत्र
अनुमानेन कश्चित् कर्ता ईश्वरः सिद्ध्यति। सः कथं सिद्ध्यति इत्युक्ते सर्वज्ञत्वादि गुण विशिष्टः एव सिद्ध्यति। यदि ईश्वरः मूढः वा अल्पज्ञः वा सिद्ध्येत् तर्हि सृष्ट्यादिकं कर्तुं नैव प्रभवति। तथा च यः ईश्वरः ईश्वर कल्पक प्रमाणेन सिद्ध्यति अथवा ईश्वर साधक प्रमाणेन सिद्ध्यति, सः ईश्वरः कथं सिद्ध्यति इत्युक्ते धर्म सर्वज्ञत्वादि धर्म विशिष्टतया एव सिद्ध्यति। तथा च धर्मिग्राहकेन प्रमाणेन धर्मिणः कश्चन धर्मः अपि सिद्ध्यति। प्रकृते सर्वज्ञत्वादिकम् ईश्वरस्य धर्मः, सः धर्मः धर्मिग्राहकेन प्रमाणेन अर्थात अनुमान प्रमाणेन एव सिद्ध्यति। एवमेव प्रकृते अपि अज्ञानं कथं सिद्ध्यति इत्युक्ते सत्यं नैव सिद्ध्यति, आत्मनि अध्यस्ततया एव सिद्ध्यति। किमर्थम् आत्मनि अध्यस्ततया सिद्ध्यति इत्युक्ते तत्र उपादान उपादेयोः साजात्यं वक्तव्यम् इति कश्चन नियमः। उपादानं यथा अस्ति तद्वदेव उपादेयं कार्यम् अपि भवति। तन्तुः उपादान कारणं यद्वर्णि यद्रूपवत् भवति तद्रूपवान् एव पटः अपि भवति इति लोके दृष्टम्। इदानीं प्रकृते यत् कार्यं वर्तते तदपि भ्रमात्मकम् एव, अध्यस्तम् एव, तथा च कारणम् अपि अध्यस्तम् एव भवेत् इति स्थितिः। अतः कारणं यत् अज्ञानं तत् आत्मनि अध्यस्ततया एव सिद्ध्यति। किंच श्रुतिः आत्मनि यः कोऽपि पदार्थः सत्यः नास्ति इति कथयति। अतः अपि आत्मनि अध्यस्ततया एव अज्ञानं सिद्ध्यति इति वक्तव्यम्। एतावत् पर्यन्तम् अज्ञानम् अनुमानेन वा अर्थापत्ति प्रमाणेन वा सिद्ध्यति इति उक्तम्। इदानीं साक्षात् प्रत्यक्षानुभवं प्रदर्शयन्ति। अहं न जानामि इति प्रतीति सिद्धम् अज्ञानम् इति। अहं न जानामि, अहं कस्यचित् समीपे गत्वा पृच्छामि किं भवान् अद्वितीयम् आत्मतत्त्वं जानाति वा इति। सः कथयति अहम् अद्वितीयम् आत्मतत्त्वं न जानामि इति। तथा च अहं न जानामि इति प्रतीति सिद्धं यद्वर्तते तदेव अज्ञानम्। इदानीं प्रतीति सिद्धं यद् अज्ञानं तत् किं प्रमाणैः वेद्यं वा इति प्रश्नः। यथा अहं घटं जानामि इत्यत्र घटः चक्षुषा अवगम्यते, एवं चक्षुरादि प्रमाणेन अज्ञानम् अवगम्यते वा इति प्रश्ने सति तत्र उच्यते अज्ञानस्य अनुभवार्थं न प्रमाण अपेक्षा अस्ति। किमर्थं? कदापि अज्ञानम् अस्ति चेत् भासते एव, तथा च प्रमाण व्यापारं विना एव अज्ञानं प्रतीयते। अतः अज्ञानं साक्षि प्रतीति सिद्धम् इति उच्यते, साक्षिणा प्रकाश्यते इति अभिप्रायः। सर्वेपि पदार्थाः साक्षिणा भास्यन्ते एव, इदं वयं पश्चात् पठामः। परन्तु प्रकृते यत् अज्ञानं सिद्ध्यति इदानीम् अनुमानेन वा अथवा इदानीम् अहं न जानामि इत्यत्र अनुभवे यः विषयः अज्ञानं तत्तु साक्षिणा एव प्रकाश्यते, प्रमाण व्यापारेण न प्रकाश्यते इति अभिप्रायः। इतः परं पंक्तिं पठामः। क्षम्यताम्, अन्यः एकः अंशः अवशिष्टः। अनिर्वाच्यम् अज्ञानमेव तत्। अनिर्वाच्यम् अनिर्वाच्यम् इत्युक्ते सत् शब्देन असत् शब्देन वा निर्वक्तुं न शक्यते इति अर्थः।
यत् सत् तत् कदापि न बाध्यते। सत् नाम किम् इत्युक्ते यत् कदापि न बाध्यते, त्रिषु कालेषु अपि न बाध्यते यत्, तत् असत् तत् सत् इति उच्यते। असत् नाम किम् इत्युक्ते यत् सत्वेन न प्रतीयते तत् असत्, अर्थात शशशृंगादिकम् असत्। शशशृंगादिकं सत् सत् इति नैव प्रतीयते। इदं तु सदपि न असदपि न। किमर्थं? सत् नाम यत् न क्लेशो नास्ति इति भाति, पुनः प्रयासः मास्तु, अत्र डिस्टर्ब भवति। हाँ, सत् नाम किं? क्षम्यतां, क्षन्तव्यः। हाँ, इदम् अज्ञानं सदपि न असदपि न। सत् किमर्थं न इत्युक्ते यतः इदम् अज्ञानम् अग्रे बाध्यते, अतः इदं सत् न। यत् न बाध्यते त्रिषु कालेषु तत् सत् इति उक्तमासीत्। प्रकृते इदं तु अज्ञानं बाध्यते, अतः सत् न। यत् सत्वेन न प्रतीयते तत् असत् इति उक्तम्। अज्ञानं तु सत्वेन प्रतीयते, अज्ञानम् अस्ति इति प्रतीतिः अस्ति, अतः अज्ञानम् असदपि न। तथा च अज्ञानं सच्छब्देनापि निर्वक्तुं न शक्यते, असच्छब्देनापि निर्वक्तुं न शक्यते इति कृत्वा सदसद्भ्यां भिन्नम् अज्ञानम्। इदमेव शास्त्रे सदसद्भ्याम् अनिर्वचनीयम् इति उच्यते, अथवा अनिर्वचनीयम् इति कथ्यते। इदानीं पंक्तेः अर्थः जातः इति भावयामि, पंक्तिं पठामि, पश्यन्तु। कल्प्यमानञ्च तत् अद्वितीये आत्मनि अध्यस्ततया एव धर्मिग्राहकमानेन सिद्ध्यति इति न जानामि इति साक्षिप्रतीति सिद्धम् अनिर्वाच्यम् अज्ञानमेव तत्। इतः परम् अज्ञानम् इति शब्दं श्रुत्वा केचन ज्ञानस्य अभावः अज्ञानम् इति चिन्तयन्ति। तद् तस्य पक्षस्य निरासः कर्तव्यः अस्ति। अज्ञानं भावरूप इति वेदान्तिनः वदन्ति। भावरूपम् इति कथनस्यापि कश्चन अभिप्राय विशेषो वर्तते। अभावभिन्नम् इत्येव बोधयितुम् इष्यते वेदान्ते। तद् मनसि स्थापयित्वा एव भावरूपं भावरूपम् इति प्रयोगः क्रियते। तत् कदाचित् अग्रिमेषु ग्रन्थेषु अध्येतुं पठामः इति भाति। प्रकृते तावत् भावरूपम् इत्येव पठन्तः गच्छामः। इदं यत् अज्ञानं वर्तते तत् अभावरूपं न, तदेव कथयन्ति। न च इदम् अभावरूपं न ज्ञानम् अज्ञानं, ज्ञानस्य अभावः अज्ञानम् इति नैव चिन्तनीयम्। किमर्थम्? अग्रिमां पंक्तिं पश्चात् पठामि, ततः प्राग् विचारं कथयामि। सत्यं ज्ञानम् अनन्तं ब्रह्म इति श्रुतिः वर्तते। तया श्रुत्या ज्ञानं ब्रह्म इति उच्यमानमस्ति। तथा च आत्मा ज्ञानस्वरूपः इति अवगम्यते। इदम् एकं स्वरूपज्ञानं वेदान्ते उच्यते। अन्यद अपि ज्ञानं वर्तते, वृत्तिरूपं ज्ञानम्। इदं वयं पश्चात् पठामः, प्रक्रिया निरूप्यते, तदानीं पठामः। इदानीं तु ईषदेव कथ्यते। यदा अहं चक्षुषा घटं पश्यामि तदा अहम् अनुभवामि, अहं घटं जानामि इति। घटज्ञानं मम उत्पन्नम् इति वा अनुभवो वर्तते। इदानीम् अत्रापि किञ्चित् ज्ञानम् अनुभूयमानमस्ति, व्यवह्रियमाणं वर्तते। इदं यत् ज्ञानं वर्तते तत् वृत्तिरूपं ज्ञानम् इति वेदान्तशास्त्रे व्यवह्रियते। तथा च शास्त्रे अस्मिन् ज्ञानं द्वयम् अस्ति इति, ज्ञानद्वयम् अस्ति इति प्रकृते स्वीकुर्मः। एकं स्वरूपज्ञानं, द्वितीयं वृत्तिरूपं ज्ञानं। वृत्तिरूपं ज्ञानं नाम यदा इन्द्रियस्य अर्थेन सह सन्निकर्षो भवति तदानीं मनसः कश्चन परिणामविशेषो जायते, सः परिणामविशेषः एव वृत्तिरूपं ज्ञानम् इत्यनेन व्यवह्रियते इति स्थितिः। प्रश्नः इतः परं क्रियते। त्वया ज्ञानस्य अभावः अज्ञानम् इति उच्यमानम् अस्ति।
किं सत्यं ज्ञानम् अनन्तं ब्रह्म इत्यत्र यत् स्वरूपज्ञानम् उक्तम् आत्मस्वरूपज्ञानम् उक्तं तस्य अभावः अज्ञानं वा अथवा वृत्तिरूपं यत् ज्ञानं तस्य अभावः अज्ञानं वा इति अत्र विकल्पः क्रियमाणः अस्ति। स्वरूपं ज्ञानं यद् वर्तते आत्मस्वरूपं ज्ञानं यद् वर्तते तस्य अभावः अज्ञानम् इति विवक्षा अस्ति वा अथवा वृत्तिरूपं यत् ज्ञानं वर्तते तस्य अभावः अज्ञानम् इति विवक्षा वर्तते वा इति उभयथापि दोषाः भवन्ति। स्वरूपं यत् ज्ञानं वर्तते तस्य अभावः अज्ञानम् इति वक्तुं न शक्यते। किमर्थं? स्वरूपज्ञानं तु नित्यं, तच्च नित्यम् इति कृत्वा तस्य अभावः कदापि न सिद्ध्यति। तथा च स्वरूपज्ञानस्य अभावः अज्ञानम् इति वक्तुं न शक्यते। अस्तु, तर्हि वृत्तिरूपज्ञानस्य अभावः अज्ञानम् इति वदामः। वृत्तिरूपं ज्ञानं तु अनित्यं वर्तते, कदाचित् जायते। यदा इन्द्रियस्य अर्थैः सह सन्निकर्षः तदानीं वृत्तिरूपं ज्ञानं जायते, अन्यथा तु वृत्तिरूपं ज्ञानं नास्ति। अतः वृत्तिरूपज्ञानस्य अभावः अज्ञानम् इति वदामः इति चेत् तदपि नैव भवति। किमर्थम् इत्युक्ते एतत् अवगमनार्थम् ईषत् अवगन्तव्यमस्ति, तद् निरूपयामि। एकं क्षणम्। जानामि इत्यत्र ज्ञानस्य अभावः विषयीक्रियते। कस्य ज्ञानस्य अभावः? वृत्तिरूपज्ञानस्य अभावः विषयीक्रियते इति पूर्वपक्षिणा कथितमस्ति। अत्र वयं अत्र स्थलेषु काचित् प्रक्रिया अस्ति, तां प्रक्रियां आदौ पश्यामः। घटज्ञानस्य अभावः भूतले दृश्यते इति एकं स्थलम्। घटस्य अभावः भूतले अस्ति, तद् मया दृश्यते। घटः यः वर्तते सः अत्र प्रतियोगी, भूतलं भवति अनुयोगी। यस्य अभावः दृश्यते सः प्रतियोगी, यस्मिन् अभावः दृश्यते सः अनुयोगी इति स्थितिः। इदानीं घटस्य अभावः दृश्यते चेत् घटः भवति प्रतियोगी, भूतलं भवति अनुयोगी, भूतले दृश्यते इति कृत्वा। अत्र कश्चन नियमः वर्तते। अभावज्ञानं प्रति प्रतियोगिज्ञानम् अनुयोगिज्ञानं कारणम् इति। अभावज्ञानं तदा एव भवति यदा प्रतियोगिज्ञानं भवति, अनुयोगिनः च ज्ञानं भवति। इदानीं घटस्य अभावः भूतले दृश्यते चेत् घटः प्रतियोगी, तस्य घटस्य ज्ञानं भवेत्, भूतलस्य च ज्ञानं भवेत्। यदि उभयोः अन्यतरस्य ज्ञानं नास्ति तर्हि भूतले घटाभावः ग्रहीतुं न शक्यते इति स्थितिः। प्रकृते इदानीं पश्यामः। अहम् आत्मानं न जानामि इति अनुभवः। अत्र ज्ञानस्य अभावः विषयीक्रियते इति तेन उच्यमानम् आसीत्। इदानीं घटस्य अभावः इति स्थले ज्ञानस्य अभावः अस्ति। सम्यक् अवगन्तव्यम्, अन्यथा क्लेशः भवति। घटस्य अभावः पूर्वम् उच्यमानः आसीत्, इदानीं घटाभावस्थले ज्ञानस्य अभावः अस्ति। भूतलस्थले आत्मा वर्तते, आत्मनि ज्ञानस्य अभावः दृश्यमाणः अस्ति। भूतले घटाभावः दृश्यमाणः आसीत् पूर्वं यथा तद्वत्। इदानीम् अभावबुद्धिं प्रति किं कारणम् इत्युक्ते प्रतियोगी ज्ञानं कारणम्, अनुयोगी ज्ञानं कारणम्। अभावबुद्धिं प्रति प्रतियोगी बुद्धिः, अनुयोगी बुद्धिः कारणम् इति प्रागेव नियमः उक्तः। तदनुसारेण इदानीं ज्ञानं प्रतियोगी, ज्ञानविषयकं ज्ञानम् अपेक्षितं, तदानीम् एव ज्ञानस्य अभावः ग्रहीतुं शक्यते। यदा घटाभावः दृश्यमाणः आसीत्
तदानीं घटज्ञानम् अस्ति चेत् घटाभावः ग्रहीतुं शक्यते स्म। एवमेव प्रकृते आत्मनि ज्ञानाभावः ग्रहणीयः चेत् प्रतियोगिनः ज्ञानस्य ज्ञानम् अपेक्षितम्। यदि ज्ञान विषयकं ज्ञानम् अस्ति तर्हि ज्ञानाभावः अस्ति इति कथं वक्तुं शक्यते? सर्वथा इदं विरुद्धम् एव। पुनः उच्यते घटज्ञानस्य क्षम्यतां घटस्य अभावः भूतले दृश्यते। तत्र घटविषयकं ज्ञानम् अस्ति चेदेव ज्ञानं भवितुम् अर्हति, न अन्यथा। एवमेव आत्मनि यदि ज्ञानाभावः ग्रहणीयः तर्हि ज्ञान विषयकं ज्ञानं प्रतियोगी ज्ञानम् अपेक्षितम्। ज्ञान अभावः विषयीक्रियते, तत्र ज्ञानं प्रतियोगी ज्ञानस्य ज्ञानं यदि अस्ति तर्हि ज्ञानाभावः अस्ति इति कथं वक्तुं शक्यते? वक्तुं न शक्यते। एवमेव भूतलज्ञानं तत्र अपेक्षितमासीत्, प्रकृते तावत् आत्मविषयकं ज्ञानम् अपेक्षितं। किमर्थम्? आत्मनि एव ज्ञानाभावः। यदि तावत् आत्मविषयकं ज्ञानम् अस्ति तर्हि ज्ञानाभावः अस्ति इति कथम् उच्यते? इदं विरुद्धं। तथा च यदि तावत् ज्ञानाभावः आत्मनि ग्रहणीयः तर्हि आत्मविषयकं ज्ञानम् अपेक्षितं, ज्ञान विषयकं ज्ञानं च अपेक्षितं। यदि ज्ञानम् अस्ति, प्रतियोगी ज्ञानम् अस्ति, आत्मज्ञानम् अस्ति, अनुयोगी ज्ञानम् अस्ति, तर्हि ज्ञानं नास्ति इति कथनं तु विरुद्धम्। यदि तावत् आत्मविषयकं ज्ञानं नास्ति अर्थात् अनुयोगी ज्ञानं नास्ति, किंच प्रतियोगी ज्ञानं च नास्ति, तर्हि कारणं तु नास्त्येव। अभाव ज्ञानं प्रति प्रतियोगी ज्ञानम् अनुयोगी ज्ञानं कारणम् इति प्रागेव उक्तं। प्रकृते ज्ञानस्य अभावः दृश्यते इत्युक्ते ज्ञानं प्रतियोगी, ज्ञानं यदि नैव गृहीतम् अस्ति तर्हि प्रतियोगी ज्ञानं नास्ति इति कृत्वा अभाव ज्ञानं भवितुं नार्हति। तथा च स्वरूपं ज्ञानम् इति स्वीक्रियते चेत् तदानीम् अपि उपपादनं न शक्यते। वृत्तिरूपं ज्ञानम् इति स्वीक्रियते चेत् तदानीम् अपि उपपादयितुं न शक्यते इति जातम्। इदानीम् इदमेव पङ्क्तिद्वये लिखितमस्ति, पश्यन्तु। ज्ञानस्य नित्यत्वेन तदभावानुपपत्तेः इत्युक्तत्वात् स्वरूपं ज्ञानं नित्यं वर्तते, तस्य नित्यत्वेन तदभावानुपपत्तेः इत्युक्तत्वात् तदभावः उपपादयितुं न शक्यते। यदि तावत् वृत्तिरूपं ज्ञानं स्वीक्रियते तदा का स्थितिः? धर्मि प्रतियोगी ज्ञान अज्ञानाभ्यां च व्याघातापत्तेः। व्याघातः नाम विरोधः। धर्मी इत्यनेन अनुयोगी विवक्षितः अस्ति, प्रतियोगी शब्दस्तु प्रसिद्ध ज्ञातः एव। धर्मि प्रतियोगी ज्ञानं यदि अस्ति तर्हि ज्ञानाभावः भवितुं नार्हति। एवं स्थिते धर्मि प्रतियोगी ज्ञानमपि अस्ति, ज्ञानाभावः अपि अस्ति इति कथनं तावत् विरुद्धम् एव। धर्मि प्रतियोगी ज्ञान अज्ञानाभ्यां च व्याघातापत्तेः। इतः परम् अन्यः संशयः, भ्रमः एव अज्ञानं भवतु इति, अथवा संशयो वा अज्ञानं भवतु, अथवा भ्रम संशय तत्संस्कार परंपरा अज्ञानं भवतु इति। कः अभिप्रायः इत्युक्ते, वयं यम् अध्यासं वदामः, अध्यासः क्षम्यताम्, यत्र वयम् अध्यास पदप्रयोगं कुर्मः अथवा अध्यासः इति व्यवहारं कुर्मः, तत्र अविद्या इति व्यवहारं कुर्वन्ति योगिनः तथा सांख्याः। इदं प्रसिद्धमेव वर्तते। अनित्य अशुचि दुःख अनात्मसु नित्य शुचि सुखात्मक ख्यातिः अविद्या इति प्रसिद्धं योगसूत्रम्। अविद्या नाम का इत्युक्ते भ्रान्तिः एव अविद्या इति तेषां पक्षः। अविद्या इत्युक्ते भ्रमस्य कारणम् अविद्या इति अस्माभिः निरूपितं खलु, तन्न अज्ञानं नाम भ्रमस्य कारणम् इति निरूपितं खलु, तन्न, किन्तु भ्रमः एव इति तेषाम् आशयः। संशयः वा
अविद्या भवतु, संशयः अविद्या भवतु इति। अनन्तरं तत्संस्कार परंपरा वा अविद्या भवतु, भ्रम संस्कार परंपरा अविद्या भवतु इति अभिप्रायः। कः अर्थः? पूर्वस्मिन् जन्मनि कश्चन भ्रमः जातः आसीत्, अहं मनुष्यः इत्यादि रूपेण। तेन भ्रमेण संस्कारः जातः, तत्संस्कारात् इदानीं भ्रमः अनुभूयते, इदानीं भ्रमः अनुभूतः अस्ति, ततः संस्कारः जायते, संस्कारानन्तरं पुनः अग्रिमजन्मनि पुनः भ्रमः जायते, इत्येवं रूपेण भ्रम संस्कार परंपरा एव अविद्या भवतु इति प्रश्नस्य इति केचन अभिप्रयन्ति। तत्र उच्यते इदं सर्वम् अज्ञानम् अथवा अविद्या भवितुं नार्हति। किमर्थम् इत्युक्ते अज्ञानम् अस्माभिः प्रत्यक्षतया अनुभूयते। अज्ञानम् अस्ति वा इति अहं पृच्छामि कञ्चित्, सः वदति अवश्यम् अज्ञानम् अस्ति इति। कथम् अवगच्छामि? प्रत्यक्षतः अहम् अवगच्छामि इति वदति। परन्तु भ्रमः वा भवतु, संशयो वा भवतु, तत्संस्कार परंपरा वा भवतु, सर्वदा प्रत्यक्षम् इति नास्ति। अतीत अनागताः अनेके भ्रम संस्कार संशयादयः सन्ति, ते कथं प्रत्यक्षीकर्तुं शक्यन्ते? प्रत्यक्षीकर्तुं नैव शक्यन्ते। संस्कारस्तु सर्वदा अप्रत्यक्षः एव। तथा च अज्ञानं तावत् प्रत्यक्षतया अनुभूयमानम् अस्ति, भ्रमादिकं तावत् प्रत्यक्षं न। अतः भ्रमादिकम् अज्ञानं भवितुं नार्हति। पंक्तिः पठ्यते, पश्यन्तु। नापि भ्रम संशय तत्संस्कार परंपरा रूपम् अज्ञानम् इति अन्वयः। अपरोक्षत्वात् अज्ञानं भ्रमादि रूपं भवितुं नार्हति। किमर्थम्? अपरोक्षत्वात्। एतेषां का स्थितिः उच्यते? अतीत अनागत भ्रम तत्संस्काराणां च अपरोक्षत्वेन ज्ञातुम् अशक्यत्वात्। अज्ञानं तु अपरोक्षं वर्तते, अतीत अनागत भ्रमादयस्तु अपरोक्षतया ग्रहीतुं नैव शक्यन्ते। अतः किं? भ्रमादयः अज्ञानपदेन अज्ञानं भवितुं नार्हन्ति इति जातम्। इतः परम् अन्यः अपि हेतुः उच्यते। अज्ञानम् अभावरूपं भवितुं नार्हति आवरणात्मकत्वात् इति। यः आवरणं करोति सः अभाव भिन्नः एव इति लोके दृष्टम्। यथा कश्चन घटो वर्तते, घटस्य आवरणं क्रियते पटेन, तथा च घटस्य आवरणं विद्यमानेन अभावभिन्नेन पटेन कर्तुं शक्यते। अभावात्मकः कश्चित् पदार्थः आवरणं करोति इत्येतद् विरुद्धम्। परन्तु इदं यत् अज्ञानं वर्तते तत् वक्ष्यमाण प्रकारेण, इदानीं तु न निरूपितमस्ति, वक्ष्यमाण प्रकारेण आवरणं करोति इति स्थितिः। तथा च आवरणं करोति इति कृत्वा इदम् अज्ञानम् अभावरूपं भवितुं नार्हति। कदाचित् अत्र नैयायिकाः पृच्छन्ति, भोः तेजसः अभावः तमः, तमः तावत् आवरणं करोति। आवरणं नाम किम् इत्युक्ते विद्यमानः अपि पदार्थः यथा न गृह्येत तथा प्रतिबन्धकरणम् एव खलु आवरणं। तथा च तमसः अभावरूपत्वं वयं वदामः, तेजसः अभावः तमः इति वयं वदामः। अतः अभावेन अपि आवरणं शक्यते खलु इति चेत् तत्र प्रथमं समाधानं तु इदमस्ति, वयं तावत् तेजसः अभावः तमः इति नैव अभ्युपगच्छामः। किमर्थम् इत्युक्ते श्रुत्यादि विरोधाः सन्ति, तत्तु अन्यत्र एव द्रष्टव्यमस्ति। तथा च प्रथमं समाधानं वयं वयं तमसः अभावरूपत्वं नाभ्युपगच्छामः इति। यदि इतोपि नैयायिकस्य आदरः अस्ति तर्हि हेत्वन्तरं कथ्यते। अत्र पश्यन्तु, अज्ञानम् अभावरूपं भवितुं नार्हति। किमर्थं? भ्रमादि उपादानत्वात् इति। यत् अभावरूपं वर्तते तत् यत्किंचित् पदार्थं प्रति उपादानम् इति लोके न दृष्टम्। उपादानं कारणं नाम नैयायिकानां समवाय
प्रकरणस्थानीयम्। हाँ, प्रकृते घटस्य उपादानं किम् इत्युक्ते कपालः इति वा मृद् इति वा कथ्यते। मृद् वा कपालः वा भावरूपम् एव भवेत्। अभावरूपं यत्किञ्चित् किंचित कार्यं प्रति कारणम् इति नैव लोके दृष्टम्। प्रकृते तावत् इदं यत् अज्ञानम् अस्माभिः अनुमानेन कल्पितं वर्तते तत् भ्रमं प्रति उपादानं, तथा च भ्रमं प्रति उपादानम् इदम् अज्ञानम् इति कृत्वा इदम् अज्ञानम् अभावरूपं भवितुं नार्हति। पंक्तिं पठामि, इदानीं पश्यन्तु। आवरणात्मकत्वात् भ्रमादि उपादानत्वात् च, अत्र एव समापनं कर्तव्यमस्ति। हाँ, इतः परम् आत्मनः निर्विकारत्वात् इति कथनात् प्राक् संगतिः योजनीया, अन्यथा अर्थान् अवगम्यते। वाक्यं तु एवमेव अस्ति, आवरणात्मकत्वात् भ्रमादि उपादानत्वात् च आत्मनः निर्विकारत्वात् कापि संगतिः नैव प्रतिभाति, परन्तु संगतिः योजनीया। किमित्युक्ते पूर्वपक्षी वदति, भोः आत्मा एव उपादानम् अस्तु, भ्रमस्य उपादानं किम् इत्युक्ते आत्मा एव उपादानम् अस्तु, अज्ञानम् उपादानम् इति किमर्थं स्वीकर्तव्यम्? तथा च आत्मा एव उपादानम् इति स्थिते उपादानं कारणम् अज्ञानम् इति कृत्वा तद् अभावरूपं भवितुं नार्हति इति यत् कथनं तद् भवितुं नार्हति इति यदि कदाचित् सः वदेत्, तदानीं वयं वदामः आत्मनः निर्विकारित्वात्, आत्मनि विकाराः नैव सम्भवन्ति। अतः आत्मा भ्रमं प्रति उपादानम् इति कथनं न युक्तं। भ्रमं प्रति उपादानम् इति कथनं न युक्तम् इत्यस्य अभिप्रायः परिणामी उपादानं भवितुं नार्हति इत्येव। परिणामी उपादानं नाम किम् इत्यादिकं किञ्चित् पश्चात् निरूप्यते। अतः ये शास्त्रे प्रवेशं प्राप्तवन्तः ते तु झटिति अवगच्छन्ति, अन्येषां कृते तु पश्चात् निरूपयामि, तदानीं तु अवगम्यते। पश्यन्तु, आवरणात्मकत्वात् भ्रमादि उपादानत्वात् च आत्मनः निर्विकारत्वात् एवं जातम्। इतः परं सः प्रकारान्तरेण आक्षिपति, अस्तु आत्मा यः वर्तते सः विकारी न, अतः तद् उपादानं न इति यदुक्तं तत्तु सम्यक्, परन्तु अंतःकरणं तु उपादानं भवितुम् अर्हति खलु इति। अंतःकरणं कथम् उपादानम् इत्युक्ते सः निरूपयति, स्वप्नावस्थायां तावत् गजादयः अनुभूयन्ते, रथादयः अनुभूयन्ते, तादृश गजादि रूपेण परिणामं कः प्राप्तवान् इत्युक्ते अंतःकरणम् एव गजादि रूपेण परिणमते इति वेदान्ते कश्चित् पक्षः वर्तते। तथा च अंतःकरणम् एव गजादि रूपेण परिणमते इति स्थितम्। तथा च इमम् अंशं मनसि स्थापयित्वा सः वदति, अंतःकरणम् एव भ्रमादीनाम् उपादानं भवतु, यथा स्वप्नस्थले गजादि उपादानं गजादि आकारेण परिणामं कः प्राप्नोति इत्युक्ते अंतःकरणमेव, तथा च गजादीनाम् उपादानम् अंतःकरणमेव, यथा तद्वत् प्रकृते भ्रमं प्रत्यपि उपादानम् अंतःकरणम् अस्तु इति चेत् तदपि वक्तुं न शक्यते। किमर्थं वक्तुं न शक्यते इत्युक्ते अंतःकरणम् अपि अज्ञानजन्यं वर्तते, अतः अंतःकरणम् अपि भ्रमं प्रति उपादानम् इति वक्तुं नैव शक्यते। अंतःकरणं कथम् उत्पन्नम् इति प्रश्नः अवशिष्यते। अंतःकरणं कथम् उत्पन्नम् इत्युक्ते पुनः अज्ञानं कल्पनीयमेव भवति। स्वप्नस्थले यद् निरूपितं तत्तु न निराक्रियते, परन्तु सर्वत्रापि अंतःकरणमेव उपादानम् इति तु नैव अभ्युपगम्यते। तदेव कथितम् अंतःकरणादेश्च तज्जन्यत्वात् अज्ञानजन्यत्वात् इति अभिप्रायः। इतः परं काश्चन श्रुतयः उक्ताः सन्ति, ताभिः श्रुतिभिः अपि आत्मनः क्षम्यताम् अज्ञानस्य भावरूपत्वम् अवगम्यते। इदानीं श्रुतिं पश्यामः, देवात्मशक्तिं स्वगुणैर्निगूढाम् इति गुणवत्वश्रुतेश्च, तत्र
किं कारणं जगतः कारणं किम् इति ऋषयः आलोचनां कर्तुम् आरब्धवन्तः। श्वेताश्वतरोपनिषदि इयं कथा आयाति। तत्र आत्मा तु निर्विकारी वर्तते, आत्मा निर्विकारी अस्ति इति कृत्वा कथं जगतः उत्पत्तिः भवितुम् अर्हति इति तदानीं ते ध्यानं कर्तुम् आरब्धवन्तः। तदानीं मायां दृष्टवन्तः इति तत्र कथा अस्ति। तत्र ते ध्यानयोगानुगताः अपश्यन् देवात्मशक्तिं स्वगुणैर्निगूढाम् इति। देवस्य आत्मभूता इयं शक्तिः। सम्यक् देवस्य आत्मभूतां शक्तिं ऋषयः अपश्यन् स्वगुणैः निगूढाम्। स्वगुणैः निगूढाम् इत्यत्र सत्वं रजः तमः इति त्रयः गुणाः तैः गुणैः निगूढाम् घटिताम् इति अर्थः। तथा च स्वगुणैः सत्वरजस्तमो गुणैः निगूढाम् घटिताम् अविद्याम् अथवा देवस्य शक्तिम् अपश्यन् ऋषयः। अनेन किम् अवगम्यते? त्रयः गुणाः सन्ति अज्ञाने। त्रयः गुणाः सन्ति चेत् किम् आगतम् इत्युक्ते भोः गुणाः तावत् भावपदार्थे भवितुम् अर्हन्ति, अभावपदार्थे तु भवितुं नार्हन्ति। तथा च अज्ञानम् अभावरूपं भवितुं नार्हति। अग्रे मायां तु प्रकृतिं विद्यान् मायिनं तु महेश्वरम्। अत्र पश्यन्तु, प्रकृतिं विद्यात् इति कथनं कृतमस्ति। प्रकृतिशब्दः तावत् उपादानकारणे एव प्रयुज्यते। तथा च माया जगत् प्रति उपादानम् इति कथितमस्ति। उपादानं तावत् भावरूपम् एव, उपादानं कारणं तावत् अभावपदार्थः भवितुं नार्हति। अतः माया भावरूपा एव। मायां तु प्रकृतिं विद्यात् मायिनं तु महेश्वरम्। इन्द्रो मायाभिः पुरुरूप ईयते। इन्द्रः इति परमेश्वर्ये इति धातुः, तेन धातुना निष्पन्नः अयम् इन्द्रशब्दः। तथा च इन्द्रः इत्यनेन परमेश्वरः अत्र विवक्षितः अस्ति। इन्द्रः मायाभिः, मायायाः शक्ति, मायायाः याः शक्तयः सन्ति ताभिः शक्तिभिः इति विवक्षा वर्तते। अज्ञानम् एकम् एव इति कृत्वा मायाभिः पुरुरूप ईयते। पुरुरूपः नानारूपः, ईयते ज्ञायते इति अभिप्रायः। अग्रिमं वाक्यमस्ति अनृतेन हि प्रत्यूढाः नीहारेण प्रावृताः इति। इयं श्रुतिः अप्रसिद्धा। एतावत्पर्यन्तं याः श्रुतयः उक्ताः आसन् ताः प्रसिद्धाः। इयं श्रुतिः किञ्चित् अप्रसिद्धा वर्तते। वेदान्त सिद्धान्तानुसारेण यदा वयं सुषुप्त्यवस्थां प्रति गच्छामः तदानीं सति लीनाः भवामः। सत् नाम ब्रह्म, तस्मिन् ब्रह्मणि लीनाः भवामः इति अस्ति। सम्यक् इदं सिद्धवत् कृत्वा वयं स्वीकुर्मः। ब्रह्मणि वयं सुषुप्त्यवस्थायां लीनाः चेत् किमर्थं वयं नावगच्छामः इति प्रश्नः। तदानीम् उच्यते प्रजाः अहरहर ब्रह्म गच्छन्त्यः न विन्दन्ति। किमर्थं न विन्दन्ति इत्युक्ते अनृतेन हि प्रत्यूढाः। अनृतेन अज्ञानेन इत्यर्थः। अज्ञानेन प्रत्यूढाः आच्छादितस्वभावाः, आच्छादितस्वरूपकाः इत्यर्थः। अनृतेन अज्ञानेन अस्माकं स्वरूपम् आच्छादितमस्ति। अतः वयम् अहरहः प्रतिदिनं ब्रह्म गच्छामश्चेदपि नैव जानीमः इति अर्थः। तत्र रूपकं दीयते नीहारेण प्रावृताः इति। नीहारेण इव प्रावृताः इति अभिप्रायः। नीहारसदृशेण नाम नीहार शब्दस्य अर्थः वर्तते हिमः। हिमसदृशेण क्षम्यताम्, नीहारेण इव आवृताः इति अभिप्रायः वर्तते। नीहारः नाम हिमः। हिमेन यथा आवरणं जायते तद्वत् अस्माकं स्वरूपम् आच्छादितम् इति अर्थः। श्रुतेः अर्थः जातः इति भाति। अनृतेन हि प्रत्यूढाः नीहारेण प्रावृताः इति। तत्र पूर्णं वाक्यम् एवमस्ति प्रजाः अहरहः प्रतिदिनं ब्रह्म गच्छन्त्यः न विन्दन्ति।
ब्रह्मणि लीनाः भवन्ति परन्तु नैव जानन्ति किमर्थम् अनृतेन हि प्रत्यूढाः अनृतेन अज्ञानेन आच्छादितस्वरूपकाः अतः आत्मानं नैव जानन्ति अथवा ब्रह्मणि लीनाः वयम् इति नैव जानन्ति इतः परं भूयश्चान्ते विश्वमाया निवृत्तिः इति भूयश्चान्ते विश्वमाया निवृत्तिः इत्यस्य कः अर्थः यदा गुरुः शिष्यं प्रति उपदिशति तत्त्वमसि इत्यादि रूपेण ततः अनन्तरं यस्य अन्तःकरणं शुद्धमस्ति तस्य एकवारं ब्रह्मसाक्षात्कारः जायते तदानीम् एकदा अज्ञानस्य निवृत्तिर्भवति इतः परम् अज्ञानं सर्वथा न निवर्तते प्रारब्धं कर्म अवशिष्टम् अस्ति इति कृत्वा अज्ञानम् अनुवर्तते इति स्थितिः इदानीम् अज्ञानम् अनुवर्तमानम् अस्ति पुनः पुनः बहुवारं ब्रह्मसाक्षात्काराः जायन्ते बहुवारं ब्रह्मसाक्षात्काराः जायन्ते ततः अनन्तरं यदा प्रारब्धकर्मणः परिसमाप्तिः भवति तदानीं पुनः एकदा ब्रह्मसाक्षात्कारो भवति तदानीं किं भवति इत्युक्ते मायायाः निवृत्तिर्भवति तदेव उच्यते भूयश्च पुनः अन्ते अन्ते नाम प्रारब्ध कर्म परिसमाप्तो विश्वमाया निवृत्तिः मायायाः निवृत्तिः इति कस्याम् उपनिषदि इति अहमपि नैव जानामि अवलोकनीयम् अस्ति कस्याम् उपनिषदि अस्ति इति प्रश्नः क्रियते द्रष्टव्यमस्ति इतः परम् अग्रे पश्यामः इत्यादि श्रुतिभ्यश्च माया अविद्या अनिर्वाच्यम् अनृतं तत्त्वज्ञान निवर्त्यञ्च अज्ञानमेव स्वपराध्यासे कारणम् स्वस्य अध्यासं प्रति परस्य अध्यासं प्रत्यपि अज्ञानम् एव कारणम् मया प्रागेव वक्तव्यम् आसीत् अज्ञानम् अविद्या माया इत्यादि अनेकानि पदानि वर्तन्ते समानार्थकानि पदानि एतानि एकस्मिन् एव अर्थे प्रयुज्यन्ते परन्तु कदाचित् प्रवृत्तिनिमित्तं भिद्यते एव माया इति कदा कथ्यते इत्युक्ते यदा मोहनं करोति इति अभिप्रायः अस्ति तदानीं माया इति प्रयोगः क्रियते यदा आवरणादिकं विवक्षितं तदा अविद्या अज्ञानम् इत्यादिकं कथ्यते इदं मया सरलभाषया कथितमस्ति वस्तुतः वक्तव्यम् इत्युक्ते प्रवृत्ति निमित्तं भिद्यते अर्थस्तु अस्मिन् पक्षे प्रकृते समानः एव एवञ्च स्व अध्यासं प्रति पर अध्यासं प्रति कारणम् अज्ञानं तच्च आत्मनि अध्यस्ततया सिद्ध्यति इति निरूपणं जातम् अत्र एकः प्रश्नः जायते आत्मा आत्मनि अध्यस्ततया अज्ञानं कल्प्यते इति उक्तमासीत् यदि स्व अध्यासार्थम् अज्ञानं स्वमेव अपेक्षते तर्हि आत्माश्रयः दोषः खलु इति आत्माश्रयः अन्योन्याश्रयः इत्यादि दोषाः शास्त्रे उच्यन्ते अन्योन्याश्रयः नाम स्वस्य इदं प्रथमं वदामि अन्योन्याश्रयः त्रिधा वक्तुं शक्यते आत्माश्रयः अपि त्रिधा वक्तुं शक्यते उत्पत्तौ ज्ञप्तौ स्थितौ च उत्पत्तौ अन्योन्याश्रयः नाम प्रथमस्य उत्पत्त्यर्थं द्वितीयस्य अपेक्षा अस्ति द्वितीयस्य उत्पत्त्यर्थं प्रथमस्य अपेक्षा अस्ति तर्हि सः अन्योन्याश्रयः उत्पत्तौ अन्योन्याश्रयः इति कथ्यते ज्ञप्तौ अन्योन्याश्रयः नाम एतद् ज्ञानार्थं तस्यापेक्षा तस्य ज्ञानार्थं एतदपेक्षा एवं चेत् ज्ञप्तौ अन्योन्याश्रयः स्थितौ अन्योन्याश्रयः नाम एतस्य स्थितौ नाम प्रथमस्य स्थितौ द्वितीयस्य अपेक्षा द्वितीयस्य स्थितौ प्रथमस्य अपेक्षा इत्येवम् अस्ति चेत् स्थितौ अन्योन्याश्रयः एवमेव आत्माश्रयः अपि दोषः एवमेव वर्णनीयः उत्पत्तौ आत्माश्रयः ज्ञप्तौ आत्माश्रयः स्थितौ आत्माश्रयः इति इदानीम् आत्माश्रय दोषम् आक्षिपति पूर्वपक्षी अयं दोषः प्रागेव आक्षिप्तः अस्ति यदि अज्ञानं भ्रांति कारणं कल्प्यते तद अध्यस्तं यदि कल्प्येत तर्हि आत्माश्रयः स्यात् इति पूर्वमेव एकदा उक्तमस्ति तदेव पुनः स्मर्तव्यम् अस्ति यदि अनादि अज्ञानं क्षम्यताम् अनादि इति विशेषणं प्रकृते नापेक्षितम् अज्ञानम् आत्मनि अध्यस्ततया कल्प्यते
तर्हि आत्माश्रयः दोषः। स्वस्य अज्ञानस्य उत्पत्त्यर्थम् अज्ञानं स्वमेव अपेक्षते, तथा च अज्ञानं स्वोत्पत्त्यर्थं स्वमेव अपेक्षते इति कृत्वा आत्माश्रयः दोषः इति। दोषस्य समाधानं सुलभमस्ति। यदि अज्ञानम् उत्पद्यते इति स्वीक्रियते तर्हि अवश्यम् आत्माश्रयः दोषः भवितुम् अर्हति स्म, परन्तु अज्ञानं न उत्पद्यते। अज्ञानं धर्मिकग्राहक प्रमाणेन अनादि एव सिद्ध्यति, सादि नैव सिद्ध्यति इति एकम्। द्वितीयः अंशः, यदि तावत् अज्ञानं स्वस्य ज्ञानार्थं स्वमेव अपेक्षते तर्हि ज्ञप्तौ तु आत्माश्रयः अस्ति खलु इति चेत् तदपि न। अज्ञानं स्वज्ञानार्थं स्वमेव नापेक्षते। चैतन्यम् अस्ति, चैतन्यं सर्वप्रकाशकं, तद् अज्ञानं प्रकाशयति। अतः ज्ञप्तौ अपि नास्ति आत्माश्रयः। ज्ञप्तौ कदाचित् अन्योन्याश्रयः अपि आक्षेप्तुं शक्यते। आत्मज्ञानार्थम् अज्ञानस्य अपेक्षा, अज्ञानज्ञानार्थम् आत्मनः अपेक्षा इत्येवं रूपेण अन्योन्याश्रयः अपि कदाचित् आक्षेप्तुं शक्यते। तत्र उच्यते आत्मज्ञानार्थम् अन्यस्य अपेक्षा नास्ति, केवलम् अज्ञानस्य प्रकाशनार्थम् आत्मनः अपेक्षा अस्ति। तच्च आत्मतत्त्वं स्वप्रकाशम् अस्ति इति कृत्वा अन्यस्य अपेक्षा नास्ति प्रकाशनार्थं। तथा च आत्माश्रयादि दोषाः भवितुं नार्हन्ति। पङ्क्तयः पठ्यन्ते, पश्यन्तु। न च आत्माश्रयादि दोष प्रसंगः अनादित्वेन तन्निरासात्। अनादित्वेन आत्माश्रयादि दोषाः निरस्ताः भवन्ति। अनादित्वेन उत्पत्त्यभावात्, अनादित्वम् अस्ति इति कृत्वा उत्पत्तिर्नास्ति। स्वप्रकाश आत्मनः एव तद् ज्ञप्तिस्वरूपत्वात्, स्वप्रकाशः यः आत्मा वर्तते सः एव ज्ञप्तिस्वरूपः। अतः आत्माश्रयादि दोषाः ज्ञप्तौ भवितुं नार्हन्ति इति। एवम् अज्ञानस्य विषये निरूपणं कृतं। तथा च अज्ञानं किञ्चित् अस्ति, अहं कर्ता इत्यादि ज्ञानं भ्रमः एव इत्येवं निरूपितम्। इतः परम् अध्यासक्रमादिकं निरूपणीयम् अस्ति, तत् श्वः अनुवर्तयामः इति भाति। यदि प्रश्नाः सन्ति तर्हि पृच्छन्तु। नमस्ते आचार्य। नमस्ते। माया विषये कश्चन प्रश्नः। या मा सा माया इति क्वचित् निर्वचनं श्रुतं मया। या मा सा माया इति, तेन माया अभावपदार्थः इति प्रतीतिर्भवति, किन्तु अधुनैव अस्माभिः ज्ञातं यत् अविद्या अभावपदार्थः नास्ति किन्तु भावपदार्थः एव इति। अतः कुत्र प्रदर्शितम् इति द्रष्टव्यं खलु। प्रथमं कुत्र प्रदर्शितम् इति यदा दृश्यते तदानीमेव वक्तुं शक्यते। यतः माया इति पदप्रयोगः सर्वदा कुत्रचित् विशिष्यापि यत्र माया विद्या इति भेदः अभ्युपगम्यते तत्रापि यदा मोहकशक्तिः इति अपेक्षा अस्ति, इदानीं लोके अपि प्रयोगः अस्ति खलु, अयं मायावी इति। यस्य समीपे माया अस्ति सः मायावी इति पदेन व्यवह्रियते। अतः अभावपदार्थः इति कथनं तथा नैव युज्यते माया इति पदम् आश्रित्य। यद्यपि प्रश्नः समीचीनः, परन्तु इदं कुत्र एवं निरूपितम् इति द्रष्टव्यं, तदानीमेव तत् प्रामाणिकं वा कस्मिन् अंशे प्रमाणम् इत्यादिकं सर्वं वक्तुं शक्यते। अस्तु आचार्य, सम्प्रति न स्मरामि, यदि स्मर्यते अवश्यम् अवश्यम् अवश्यम्। आचार्य, आम्, संशयस्य अप्रत्यक्षत्वं कथम्? सर्वोऽपि संशयः प्रत्यक्षः इति कथं वक्तुं शक्यते? सर्वः संशयः प्रत्यक्षः न खलु, यः कोऽपि संशयः प्रत्यक्षः भवतु। ज्ञानत्वात् प्रत्यक्षः एव। सर्वमपि ज्ञानं प्रत्यक्षमेव। भो, सर्वम् अपि ज्ञानं प्रत्यक्षम् इति केन अभिप्रायेण कथ्यते? स्वांशे प्रत्यक्षम् इति खलु। आम्, स्वांशे। स्वांशे प्रत्यक्षं भवतु, विषयांशपादाय तु कदाचित् प्रत्यक्षं न भवितुमर्हति खलु।
अतीत अनागतविषयकं संशयज्ञानं जायते, तत्र संशयः प्रत्यक्षः इति कथं वक्तुं शक्यते? सर्वोऽपि संशयः प्रत्यक्षः इति तु निरूपयितुं शक्यते वा? तदेव चिन्तनीयम्। हा, अन्यः प्रश्नः अस्ति इति। नमस्ते आचार्याः। नमस्ते। अस्माकं कृते एकं वर्क्शीट् दत्तं, तत्र किं नाम अखण्डत्वम् इति अस्ति। तत्र स्वगत सजातीय विजातीय भेदराहित्यम् इति विकल्पेषु एकम् उत्तरम्। अवश्यं। हा, तत्र वर्गे तु अन्यदुक्तमस्ति। वर्गे संसर्ग अविषयक ज्ञानजनकत्वम् इति। हा हा, अहं किञ्चित् वदामि, दृष्ट्वा वदामि, क्लेशो नास्ति। तत्र अभिप्रायः अन्यः वर्तते, परन्तु केन अभिप्रायेण पूर्वं निरूपितम् इति तु मया एकदा द्रष्टव्यं। तद् दृष्ट्वा एव अहं वक्तुं प्रभवामि। अतः कस्मिन् पाठे उक्तमस्ति इदं? प्रथमे दिने इदानीं सः पुष्कराचार्याणां पाठः जातः। हा हा, अस्तु, अहं तर्हि एकदा अवलोक्य पुनः वदामि। श्वः पाठारम्भे एव अहं कथयामि इदम्। अन्यः अस्ति आकाशपदादपि निर्विकल्पकं स्मरणं कः इच्छति। तत्र उत्तरं तु तार्किकाः। न, तत्र तु अन्यः प्रश्नः अस्ति। ग्रन्थकारस्य नाम पृष्टवन्तः सन्ति खलु? ग्रन्थकारस्य नाम, हा, तदपि एक अस्ति तद् हा, एकत्र ग्रन्थस्य नाम पृष्टमस्ति, अपरत्र ग्रन्थकारस्य नाम पृष्टमस्ति। तदनुसारेण एव योजनं कर्तव्यमस्ति। यत्र ग्रन्थस्य नाम पृष्टमस्ति तत्र ग्रन्थम् एव लिखामः, यत्र ग्रन्थकारस्य नाम पृष्टमस्ति तत्र ग्रन्थकारस्य नाम लिखामः, तावदेव। न, अत्र तु तार्किकः इति उत्तरम्। उदयनाचार्यः गङ्गेशोपाध्यायः उभौ अपि स्तः अत्र। न न, तत्र किम् इत्युक्ते मणिकाराः इच्छन्ति इति प्रायः पङ्क्तिः अस्ति खलु? तदपि अस्ति। तदनुसारेण उत्तरं विवक्षितमस्ति, तदनुसारेण एव उत्तरं विवक्षितमस्ति। तर्हि मणिकाराः ये तेषामेव नाम लिखन्ति चेत् सम्यक् उत्तरं भवति, तावदेव। अस्तु, समापयामः इति भाति खलु? यदि इतोपि प्रश्नाः सन्ति तर्हि अनन्तरं माध्यमेन वयं प्रष्टुं कोऽपि प्रश्नः अस्ति वा? एकः प्रश्नः वर्तते। आमाम्। अस्ति खलु घटस्य अभावः, घटज्ञानस्य अभावः अज्ञानस्वरूपं यदि इति वदति। किञ्चित् विषयकं ज्ञानं यत्र नास्ति तदेव अज्ञानस्य स्वरूपं, किञ्चित् विषयस्य ज्ञानं यत्र नास्ति इति यदि नैयायिकाः वदन्ति तर्हि किम् उत्तरं देयम्? प्रश्नः न अवगतः। प्रश्नः इदमस्ति, यदि घटज्ञानस्य अभावः अज्ञानस्वरूपमस्ति। एकं क्षणम्, एके वदन्ति चेत् सम्यक् अवगम्यते। नाम नाम घटज्ञानाभावः एवं भवति। घटज्ञानाभावः पटज्ञानाभावः इति एकैकज्ञानाभावः एव अज्ञानं भवतु इति वा? अस्तु न, मया प्रश्नस्य आशयः पृच्छ्यते। एवम् एकैकज्ञानस्य अभावः ज्ञानं भवतु इति प्रश्नः वा? पुनः प्रश्नं पृच्छन्तु अवश्यम्। अयं प्रश्नः उत्तिष्ठति, अस्य समाधानम् अवश्यमस्ति, अतः मया पृष्टं। समापयामः इति भाति। श्रीशङ्कराचार्यनवावतारं विश्वेश्वरं विश्वगुरुं प्रणम्य वेदान्तशास्त्रश्रवणालसानां बोधाय कुर्वे कमपि प्रबन्धम्। धन्यवादः।
नमस्ते आचार्य। महादेव मीटिंग एंड करोतु।